ॐ सूर्यो अर्यमा भगस्त्वष्टा पूषार्कसवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्या पश्चतेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अङ्गारक एव च इन्द्रो विवस्वां दीप्तांशु शुचिः सौरी शनैश्चरः। ब्रह्मा विष्णु च रुद्रश्च स्कन्दो वैश्रवणो यमः वैद्युतो जाठरश्चाग्निरैन्धनस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदाङ्गो वेदवाहनः कृतं त्रेता द्वापरश्च कलिः सर्वमराश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामा शताक्षणा संवत्सरकरो अश्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणः सागरो अंशश्च जीमूतो जीवनो हरिः भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्रष्टा संवर्तको वह्निः सर्वस्यादिर्लोलुपः अनन्तः कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वभूतनिषेवितः मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारणः धन्वन्तरिर्धूमकेतुरादिदेवो अदिते सुतः द्वादशात्मा रविर्दक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रशान्तात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेयकर्णान्वितः विकर्तनो विवस्वांश मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्महेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपनस्थापनश्चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रह्मा च सर्वदेव नमस्कृतः एकविंशतिरित्येष सव इष्टः सदा रवेः।